त्वदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्ष्यां शुभगमणिमञ्जीररणिता छलादाचक्ष्याणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणः हरिरुद्रेश्वरभृतः शिवः स्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानम्भासां प्रतिफलनरागारुणतया शरीरे शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे वृषं तन्वीमध्ये पृथुरुरसिजारोहविषये जगत्त्रातुं सम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरीरजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम् अतस्त्वाद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानामसुलभा तथा ह्येते नीताः शतमखमुखः सिद्धिमतुलां तव द्वारोपन्तस्थितिभिरणिमाद्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्यः को वा न भवति पति कैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामाशङ्गः कुरबकतरुरप्यशुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरिः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनि श्रीमहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलम् प्रकृत्यामूकानामपि च कविताकारणतया कदा धत्ते पाणि मुखकमलतम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिषपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपितपशुपाश व्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान्
प्रदीपज्वालाभिर्दिवशकरनीराजनविधिः सुधासुतेश्चन्द्रो पलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम्। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमत्शङ्करभगवतः कृतौ सौन्दर्यलहरी सम्पूर्णा।